पवित्रो वा सर्वावस्थाङ्गतोऽपि वा यः स्मरति पुण्डरीकाख्यं सवायाभ्यन्तरशुचिः ॐ सन्नो आपदन्नन्न सन्न सन्तर्नृभ्यः सन्न समुदयापः समूनः सन्तपुभ्यः द्रुपदाभिमुचानस्मिन् स्नातो गुणादीप कुन्तं पवित्रेण वाज्यमापः सुदन्तु मोहिनसः ॐ तद्विष्णुः परमं पदं सदा पश्यन्ति सूरयः दिवीव चक्षुराततम् इति पठित्वा ॐ विष्णु इति द्विराचनं कुर्यात् दक्षिणहस्ते जलं गृहीत्वा पुनः वामे स्थापयेत् ततः तज्जलेन अङ्गुष्ठमध्यमानं गभीर मुखं स्पृशेत् अङ्गुष्ठतर्जनीभ्यं चक्षुदं स्पशनं तदाङ्गुलाभ्यं श्रोत्रं स्पशनं तदङ्गुष्ठकनिष्ठाभ्यं नाभिं स्पशेत् हृदं स्पशनं सर्वाङ्गुलिभिः मूर्धनं स्पशेत् सर्वाङ्गुलिग्रे बाहुदं स्पशनम् अवशेषजलेन आचमनं मुखमाचमनं च कुर्यात्